सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ नमो भगवते वासुदेवाय। इति श्रीमद्भागवतमहापुराणं सप्तमस्कन्धः अथ सप्तमोऽध्यायः। नारद उवाच एवं दैत्यसुतैः पृष्टो महाभागवतोऽसुरः उवाच स्मयमानस्तान् स्मरन्मदनुभाषितं। प्रह्लाद उवाच पितरि प्रस्थितेऽस्माकं तपसे मन्दराचलं युद्धोद्यमं परं चक्रुः विबुधा दानवान् प्रति पिपीलिकैरयैरिव दिष्ट्या लोकोपतापनः पापेन पापो भक्षीति वाधिनो वासवादयः तेषामतिबलोद्योगं निशम्यासुरयूतपाः वध्यमानासुरैर्भीता दुद्रुवो सर्वतो दिशम् कळत्रपुत्रमित्राप्तान् गृहान् पशुपरिच्छदान् नावेक्षमानास्त्वरिताः सर्वे प्राणपरिप्सवः व्यलुम्पन् राजशिबिरम् अमराजयकाङ्क्षिणः इन्द्रस्तु राजमहिषीं मातरं मम चाग्रहीत् नीयमानां भयोद्विग्नां रुदतीं कुररीमिव यदृच्छया गतस्तत्र देवर्षिर्ददृशेपति प्रागमैनां सुरपते नेतुमर्हस्य नाघसम् मुञ्ज मुञ्ज महाभाग सतिं परपरिग्रहम् इन्द्र उवाच आस्ते स्याज्झठरे वीर्यम् अविषह्यं सुरद्विषः आस्यतां यावत् प्रसवं मोक्ष्येऽर्थपदवीं गतः। नारद उवाच अयं निष्किल्बिषः साक्षात् महाभागवतो महान् त्वया न प्राप्स्यते संस्थाम् अनन्तानुचरो बली इत्युक्तस्तां विहायेन्द्रो देवर्षिर्मानयन् वचः अनन्तप्रियभक्त्यैनां परिक्रम्य दिवं ययो ततो नो मातरं ऋषिः समानीय निजाश्रमम् आश्वास्ये होष्यतां वत्सि यावत्ते भर्तुरागमः ततेत्यवात्सीद् देवर्षेः अन्तिस्साप्यकुतो भया यावद्धैत्यपतिर्घोरात् तपसो न न्यवर्तत ऋषिं पर्यचरत्तत्र भक्त्या परमया सती अन्तर्वत्नी स्वगर्भस्य क्षेमायेच्छाप्रसूतये ऋषिः कारुणिकस्तस्याः प्राधातु भयम् ईश्वरः धर्मस्य तत्त्वं ज्ञानं च मामप्युद्दिश्य निर्मलं तत्तु कालस्य दीर्घत्वात् स्त्रीत्वान् मातुस्तिरो दधे ऋषीणानुगृहीतं मां नादुनाप्यजहात् स्मृतिः भवतामपि भूयान्मे यदि श्रद्धदते वचः वैशारथीधि श्रद्धातः स्त्रीबालानां च मे यथा जन्माध्याषडि मे भावा दृष्टा देहस्य नात्मनः फलानाम् इव वृक्षस्य कालेनेश्वरमूर्तिना आत्मा नित्यो व्ययः शुद्धः एकः क्षेत्रज्ञाश्रयः अविक्रियस्वदृग्हेतुः व्यापको संज्ञनावृतः एतैर्द्वादशभिर्विद्वान् आत्मनो लक्षणैर्परैः अहं ममेत्य सद्भावं देहादौ मोहजं त्यजेत् स्वर्णं यथा घ्रावसुहेमकारः क्षेत्रेषु योगैस्तथाभिज्ञाप्नुयात् क्षेत्रेषु देहेषु तथात्मयोगैः अध्यात्मविद्ब्रह्मगतिं लभेत।
अष्टौ प्रकृतयः प्रोक्ता तत्र एव हि तद्गुणाः विकारा षोडशाचार्यैः पुमान्येकः समन्वयात् देहस्तु सर्वसङ्घातो जगत्तस्तुरीति द्विधा अत्रैव मृगयः पुरुषो नेति नेतीत्यतत्यजन् अन्वयव्यतिर्येकेन विवेकेनोशतात्मना सर्गस्थानसमाम्नायैः विमृशद्भिरसत्वरैः बुद्धेर्जागरणं स्वप्नः सुषुप्तिरिति वृत्तयः तायेनैवानुभूयन्ते सोऽध्यक्षः पुरुषः परः येभिस्त्रिवर्णैः पर्यस्तैः बुद्धिभेदैर्क्रियोद्भवैः स्वरूपमात्मनो बुद्धेद् गन्धैर्वायुमिवान्वयात् एतद्द्वारो हि संसारो गुणकर्मनिबन्धनः अज्ञानमूलोपार्थोऽपि पुंसस्वप्न इवेश्यते तस्माद्भवद्भिः कर्तव्यं कर्मणां त्रिगुणात्मनां बीजनिर्हरणं योगः प्रवाहो परमोदियः तत्रोपायसहस्राणाम् अयं भगवतोदितः यदीश्वरी भगवती यथा यैरञ्जसारथिः गुरुशुश्रूषया भक्त्या सर्वलब्धार्पणेन च सङ्गेन साधुभक्तानाम् ईश्वराराधनेन च श्रद्धया तत्कथायां च कीर्तनैर्गुणकर्मणां तत्पादाम्बुरुहध्यानात् तल्लिङ्गेक्षार्हणादिभिः हरिः सर्वेषु भूतेषु भगवानास्त ईश्वरः इति भूतानि मनसा कामैस्तैर्साधु मानयेत् एवं निर्जितषड्वर्गैः क्रियते भक्तिरीश्वरे वासुदेवे भगवती यया संलभते रतिं निशम्य कर्माणि गुणानुतुल्यान् वीर्याणि लीलातनुभिः कृतानि यथातिहर्षोत्पुलकाश्रुगद्गदं प्रोत्कण्ठ उद्गायति रौति नृत्यति यदा ग्रहग्रस्त इव क्वचिद्धसति आक्रन्दते ध्यायति वन्दते जनम् मुहुश्वसन्वक्ति हरे जगत्पते नारायणेत्यात्ममतिर्गतत्रपः तथा पुमान्मुक्तसमस्तबन्धनः तद्भावभावानुकृताशयाकृतिः निर्दग्धबीजानुशयो महीयसा भक्तिप्रयोगेन समेत्य अधोक्षजालम्भमिहाशुभात्मनः शरीरिणः संसृतिचक्रशाथनं तद्ब्रह्मनिर्वाणसुखं विदुर्बुधाः ततो भजध्वं हृदये हृदीश्वरं कोटिप्रयासोऽसुरबालका हरेः उपासने स्वे हृतिचित्रवत्सतः स्वस्यात्मनः सख्युरशेषदेहिनां सामान्यतः किं विषयोपपादनैः रायः कलत्रं पशवः सुतादयो गृहामही कुञ्जरकोशभूतयः सर्वेऽर्थकामाः क्षणभङ्गुरायुषः कुर्वन्ति मर्त्यस्य कियत्प्रियं चलाः एवं हि लोकाः क्रतुभिः कृतामि क्षयिष्णवः सातिशयाननिर्मलाः तस्माददृष्टश्रुतदूषणं परं भक्त्यैकयेशं भजतात्मलब्धये यदध्यर्थ्येह कर्माणि विद्वन्मान्यसकृन्नरः करोत्यतो विपर्यासम् अमोघं विन्दते फलम् सुखाय दुःखमोक्षाय संकल्प इह कर्मिणः
सधाप्नोति हया दुःखम् अनीहाया सुखावृतः कामान् कामयते काम्यैः यदर्थम् इह पुरुषः स वै देहस्तु पारख्यो भङ्गुरो यात्युपैति च किमु व्यवहितापत्यधार अघारधनादयः राज्यं कोशगजामात्य भृत्याप्ता ममतास्पदाः किमेतैरात्मनस्तुच्छैः सह देहेन नश्वरैः अनर्थैरर्थसङ्काशैः नित्यानन्दमगोदधेः निरूप्यतामिह स्वार्थः कियान् देहभृतोऽसुराः निषेकादिष्वस्थासु क्लिश्यमानस्य कर्मभिः कर्माण्यारभते देहि देहेनात्मानुवर्तिना कर्मभिस्तनुते देहम् उभयं त्वविवेकतः तस्माद्धर्ताश्च कामाश्च धर्माश्च यदपाश्रयाः भजतानीहयात्मानम् अनीहं हरिमीश्वरम् सर्वेषामपि भूतानां हरिरात्मेश्वरः प्रियः भूतैर्महद्भिर्स्वकृतैः कृतानां जीवसंहितः देवोऽसुरो मनुष्यो वा यक्षो गन्धर्व एव च भजन्मुकुन्दचरणं स्वस्तिमान् स्यादियता वयम् नालं द्विजत्वं देवत्वं ऋषित्वं वासुरात्मजाः प्रीणनाय मुकुन्दस्य न वृत्तं न बहुज्ञता न दानं न तपोनिज्या न शौचं न व्रतानि च प्रीयते मलया भक्त्या हरिरन्यद्विडम्बनं ततो हरो भगवती भक्तिं कुरुत दानवाः आत्मौपम्येन सर्वत्र सर्वभूतात्मनीश्वरे दैतेया यक्षरक्षांसि स्त्रियः शूद्राव्रजौकसः खगामृगाः पापजीवाः सन्ति यच्युततां गताः एतावान्येव लोकेऽस्मिन् पुंसः स्वार्थः परस्मृतः एकान्तभक्तिर्गोविन्दे यत्सर्वत्र तदीक्षणम्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुच्चरिते दैत्यपुत्रानुशासनं नाम सप्तमोऽध्यायः। ॐ नमो भगवते वासुदेवाय।